समर्पयामि मादेश्वरि गंगा दिव्यै नमः। जलेन शीतलीकरणं पुष्पै देवताभिवन्दनम् आरोग्यार्थे आत्माभिवन्दनं परमात्माभिवन्दनं हारारतिग्रहणं हस्तौ प्रक्षालनम् मन्त्रपुष्पाञ्जलिः। ॐ जग्नेन जग्नमयं तदेवास्तानि धर्माणि प्रथमान्यासं न देहनागं महिमानः सजन्त यत्र पूरवे साभ्याः सन्ति देवाः। गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणप्रियमरङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथं। गंगा गंगेति प्रयातयोजनानां सदैरपि मुच्य सर्वपापेभ्यो विष्णुलोकं स गच्छति। नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिरमया दत्तं गृहाण परमेश्वरी। मन्त्रपुष्पाञ्जलिं समर्पयामि मादेश्वरि गङ्गादित्यै नमः। ॐ जय तीर्थानि प्रचरन्ति श्रीकास्तानि गङ्गिनः तेखाग्मुसहस्रयो जने वधन्वा निजन्मति नमः।